अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य वेव्स इत्याख्यं सम्मेलनविशेषं समुद्घाटयेत्। मुम्बै स्थिते जियो वर्ल्ड सेंटर इत्यत्र एकत्रिताः भवेयुः चलच्चित्रजगतः दिग्गजाः। चतुर्दिनानि यावत् मनोरञ्जनस्य प्रत्येकस्मिन् पक्षे भवेत् मन्थनम्। पहलगामातङ्क्याक्रमणस्य अनन्तरं भारतेन पाकिस्तानं विरुध्य कृतः इतोपि कठोरः पदक्षेपः। मे मासस्य 23 दिनाङ्कं यावत् पाकिस्तानदेशस्य विमानेभ्यः भारतं स्ववायवीयक्षेत्रे न दद्यात् प्रवेशानुमतिम्। पहलगामातङ्क्याक्रमणम् आलक्ष्य अद्य शीर्षन्यायालये भवेत् वादश्रवणम्। जनहितयाचिकायाम् उच्चतमन्यायालयस्य सेवानिवृत्तस्य न्यायाधीशस्य अध्यक्षतायां न्यायिकायोगस्य संरचनापरा अस्ति पृच्छा। यूक्रेन संयुक्तराज्य अमेरिकादेशयोः मिथः दुर्लभखनिजसहमतौ हस्ताक्षराणि। तत्रैव संयुक्तराज्य अमेरिकादेशः यूक्रेन देशस्य पुनर्निर्माणे कुर्यात् सहयोगम्। इंडियन प्रीमियर लीग इत्याख्ये प्रसिद्धे क्रिकेट क्रीडा समायोजने अद्य मुम्बै राजस्थान दलयोः मध्ये भवेत् स्पर्धा। मुम्बै दलेन विगताः 5 स्पर्धाः विजित्य क्रीडा समायोजने कृतं भव्यं पुनरागमनम्। प्रधानमंत्री नरेंद्र मोदी मुम्बै महानगरे वेव्स अर्थात वर्ल्ड ऑडियो विजुअल एंड एंटरटेनमेंट समिट इत्येतस्य समारोहस्य अद्य उद्घाटनं कुर्यात्। अद्वितीयस्य एतादृशस्य वेव्स इत्याख्यस्य प्रथमसम्मेलनस्य आयोजनं जियो वर्ल्ड कन्वेंशन सेंटर इत्यत्र भव्यरीत्या क्रियेत। सूचना प्रसारण मंत्रालयद्वारा आयोजितस्य एतस्य प्रमुखकार्यक्रमस्य उद्देश्यं विश्वस्य अग्रणी जनसञ्चारमाध्यमानाम् अथ मनोरञ्जनप्रविधिजगतोः सिद्धहस्तानां युगपत् अर्थात् एकत्र आनयनम् अस्ति। वेव्स इत्याख्यं सम्मेलनम् अद्य प्रभृति मे मासस्य 4 दिनाङ्कं यावत् आयोज्यते। एतस्मिन् सम्मेलने 90+ जनाः सहभागं करिष्यन्ति। 10,000+ प्रतिनिधयः अत्र सहभागिनः स्युः। येषु सहस्रसङ्ख्याकाः दृश्यश्रव्यसामग्रीनिर्मातारः, 300+ समवायाः अथ च 350+ नवोद्यमिनः सम्मिलिताः भवेयुः। एतस्मिन् शिखरसम्मेलने 42 पूर्णसत्राणि, 39 चक्रीयसत्राणि अथ 32 प्रशिक्षणसत्राणि च भवेयुः। पाकिस्तानद्वारा सञ्चालिताभ्यः विमानसेवाभ्यः स्ववायवीयक्षेत्रं भारतेन मे मासस्य 23 दिनाङ्कं यावत् पिहितम्। कतिपयदिवसेभ्यः पूर्वम् इस्लामाबाद प्रशासनेन भारतद्वारा सञ्चालिताभ्यः विमानसेवाभ्यः स्ववायवीयक्षेत्रस्य पिधानस्य निर्णयः कृतः आसीत्। एतस्मिन् सन्दर्भे भारतेन विशिष्टं सूचनापत्रं प्रकाशितमस्ति, यस्मिन् पाकिस्तानदेशस्य विमानानि मे मासस्य 23 दिनाङ्कं यावत् भारतीयवायवीयक्षेत्रे प्रवेशार्थं निषिद्धानि स्युः। पहलगाम इत्यत्र सञ्जातस्य आतङ्क्याक्रमणस्य अनन्तरं भारतेन एषः निर्णयः कृतः इति अवधातव्यम्। पहलगाम इत्यत्र सञ्जातम् आतङ्क्याक्रमणमालक्ष्य प्रविष्टायां याचिकायाम् अद्य सर्वोच्चन्यायालये वादश्रवणं भवेत्। याचिकायां पहलगाम आतङ्क्याक्रमणस्य अन्वीक्षणाय सर्वोच्चन्यायालयस्य सेवानिवृत्तन्यायाधीशानाम् अध्यक्षतायाम् एका न्यायिकायोगसंरचनापरा याचना कृता अस्ति। एतदतिरिच्य याचिकायां CRPF इत्येतम् आरक्षिबलं NIA इति राष्ट्रियान्वीक्षणाभिकरणं च प्रति जम्मूकश्मीरस्य पर्यटनस्थलेषु नागरिकाणां सुरक्षां सुनिश्चेतुं योजनानिर्माणसम्बद्धा पृच्छा अपि कृता अस्ति।
प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां राजनीतिकविषयाणां केन्द्रीयपरिषदा निर्णयः कृतः यत् आगामि जनगणनायां जात्याधारिता जनगणना अपि सम्मिलिता भविष्यति। मन्त्रिपरिषदः उपवेशनस्य अनन्तरम् एतां सूचनां केन्द्रीयमन्त्री अश्विनी वैष्णवः प्रदत्तवान्। एतेन उक्तं यत् कांग्रेस् इत्येतेन दलेन सर्वदा जात्याधारितायाः जनगणनायाः विरोधः कृतः अस्ति। कांग्रेस् इत्येतत् दलं जात्याधारितायाः जनगणनायाः विषयं सर्वदा स्वलाभार्थं प्रयुक्तवत् इति। कांग्रेस और इंडी गठबंधन के दलों ने जाति जनगणना के विषय को केवल अपने राजनीतिक लाभ के लिए उपयोग किया। जनगणना का विषय संविधान के अनुच्छेद 246 की केंद्रीय सूची की क्रम संख्या 69 पर अंकित है। यह केंद्र का विषय है। हालांकि कई राज्यों ने सर्वे के माध्यम से जातियों की जनगणना की है। जहां कुछ राज्यों ने यह काम सुचारू रूप से संपन्न किया है, वहीं कुछ अन्य राज्यों ने राजनीतिक दृष्टि से और गैर पारदर्शी ढंग से सर्वे किया है। इस प्रकार के सर्वे से समाज में भ्रांति फैली है। इन सभी स्थितियों को ध्यान में रखते हुए और यह सुनिश्चित करते हुए कि हमारा सामाजिक ताना बाना राजनीति के दबाव में न आए, जातियों की गणना एक सर्वे के स्थान पर मूल जनगणना में ही सम्मिलित होनी चाहिए। इससे यह सुनिश्चित होगा कि समाज आर्थिक और सामाजिक दृष्टि से मजबूत होगा और देश की प्रगति भी निर्बाध चलती रहेगी। आज दिनांक 30/4/2025 के दिन प्रधानमंत्री श्री नरेंद्र मोदी जी के नेतृत्व में राजनीतिक विषयों की कैबिनेट समिति ने यह निर्णय लिया है कि जातियों की गणना को आने वाली जनगणना में सम्मिलित किया जाए। रिसर्च एंड एनालिसिस विंग रॉ इत्येतस्य पूर्वप्रमुखः आलोक जोशी राष्ट्रीय सुरक्षा परामर्शकमण्डलस्य अध्यक्षरूपेण नियुक्तः। केन्द्रप्रशासनेन राष्ट्रीय सुरक्षा परामर्शकमण्डले परिवर्तनं कृत्वा आलोक जोशिनः नियुक्तिः कृता। ध्येयमिदं यत् राष्ट्रीय सुरक्षा परामर्शकमण्डले सदस्यरूपेण भूतपूर्वः पश्चिमवायुसेनाधिकारी एयर मार्शल पदासीनः PM सिन्हा इत्येषः, भूतपूर्वः दक्षिणसेनाधिकारी लेफ्टिनेंट जनरल AK सिंहः, सेवानिवृत्तः सैन्याधिकारी एडमिरल मोन्टी खन्ना इत्येषः च सम्मिलिताः सन्ति। एते हि सैन्यसेवाभ्यः सेवानिवृत्ताः अधिकारिणः सन्ति। सममेव राजीव रंजन वर्मा इत्येषः मनमोहन सिंहश्च भारतीयारक्षिसेवाभ्यः सेवानिवृत्तौ सदस्यौ स्तः। 7 सदस्यात्मकमण्डले सेवानिवृत्तः भारतीय विदेश सेवाधिकारी B वेंकटेश वर्मा इत्येषः अपि अत्र सम्मिलितः अस्ति। लंबितानि वादप्रकरणानि समाधातुम् अथ मध्यस्थतां संवर्धयितुं भारतीय मध्यस्थता संघः मे मासस्य 3 दिनाङ्के उच्चन्यायालयानां न्यायाधीशेभ्यः महाधिवक्तृभ्यः एकम् अखिल भारतीय सम्मेलनं दिल्ल्याम् आयोक्ष्यति। सम्मेलनस्य एतस्य उद्घाटनं राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या करिष्यति। भारतस्य अटॉर्नी जनरल पदासीनः R वेंकटरमणी इत्यसौ उक्तवान् यत् एतस्मिन् सम्मेलने 15 उच्चन्यायालयानां मुख्यन्यायाधीशाः अथ 12 राज्यानां महाधिवक्तारः सहभागं करिष्यन्ति। ह्यः अक्षय तृतीयायाः पावनावसरे उत्तराखण्डस्य चतुर्धाम्नां यात्रा समारब्धा। प्रप्रथमं प्रातःकाले गंगोत्र्याः द्वाराणि तत्र समुद्घाटितानि जातानि। अत्रावसरे उत्तराखण्डस्य मुख्यमंत्री पुष्कर सिंह धामी इत्येषः पूजां कृतवान्। सकले परिसरे भक्तैः हर हर गंगे इत्येते जयघोषाः कृताः। उत्तराखण्डस्य चतुर्धाम्नां यात्रायाः समारम्भक्रमे पावनधाम्नः यमुनोत्री इत्येतस्य धाम्नः अपि द्वाराणि अक्षय तृतीयायाः पावनावसरे ह्यः समुद्घाटितानि। वैदिकमन्त्रोच्चारैः तत्र धाम्नः द्वारं श्रद्धालुभ्यः समुद्घाटितं गतम्। एतस्मिन् अवसरे महत्यां संख्यायां श्रद्धालवः दर्शनार्थम् उपस्थिताः आसन्। उत्तराखंड राज्यस्य मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ उक्तवान् यत् उत्तराखण्डस्य चतुर्धाम्नां यात्रा अक्षय तृतीयायाः पावनावसरे समारब्धा जाता। एषा यात्रा उत्सवरूपा भवति।
राज्यप्रशासनेन सर्वाः सज्जताः एतदर्थं कृताः सन्ति। मुख्यमन्त्रिणा इदमपि कथितं यत् एषा यात्रा सुरक्षितसुगमरूपेण भवेत् इति राज्यप्रशासनस्य उद्देश्यं दायित्वं च अस्ति। आज अक्षय तृतीया है। अक्षय तृतीया के पावन पर्व पर यमुनोत्री धाम गंगोत्री धाम के आज कपाट विधिवत पूजा पद्धति से प्रारंभ हो गए हैं। आज से दर्शन शुरू हो गए हैं और हमारा प्रयास है कि आने वाले तीर्थयात्रियों को परेशानियों का सामना न करना पड़े, उनकी यात्रा सुरक्षित हो, सुगम हो। इंडियन प्रीमियर लीग इत्याख्ये प्रसिद्धे क्रिकेट क्रीडा समायोजने अद्य मुम्बई राजस्थान दलयोः भवेत् स्पर्धा। मुम्बई दलेन विगताः 5 स्पर्धाः विजित्य क्रीडा समायोजने कृतं भव्यं पुनरागमनम्। अत्रान्तरे ह्यः इंडियन प्रीमियर लीग इत्याख्ये प्रसिद्धे क्रिकेट क्रीडा समायोजने पंजाब किंग्स इत्येतेन दलेन चेन्नई सुपर किंग्स इत्येतत् दलं 4 क्रीडकानां हानिपुरस्सरं पराजितम्। पूर्वं क्रीडता चेन्नई दलेन 19 संख्याकेषु कन्दुकक्षेपचक्रेषु 90+100 धावनाङ्काः निर्मिताः। पंजाब किंग्स इत्येतत् दलं 94+100 धावनाङ्कान् निर्मीय क्रीडां विजितवत्। एतेन सह चेन्नई सुपर किंग्स इत्येतत् दलम् अस्य वर्षस्य इंडियन प्रीमियर लीग इत्याख्ये प्रसिद्धे क्रिकेट क्रीडा समायोजने प्ले ऑफ इत्येतस्मात् क्रीडाचक्रात् बहिर्भूतम्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्। Bharat welcomes the world to a new era of creativity. Wave